श्रीसूक्तम्। हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनुपगामिनीम् यस्याम् हिरण्यम् विन्देयम् कामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमज्जाम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमपह्वये श्रेर्मा देवे जुषदाम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् विशसा ज्वलन्तीम् त्रयम् लोके देवजुष्टामुदाराम् ताम् पद्मदेवीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे। आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उवैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्तिम् ददातु मे। क्षुत्पिपासामलाम् ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्दम् च सर्वानिर्नुद मे गृहात् गन्धद्वाराम् तु राधर्षाम् नित्यपुष्टाम् करेषिणीम् ईश्वरेगम् सर्वभूतानाम् तामिहोपह्वये श्रियम्। श्रेर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकोतिम् वाचः सत्यमसेमहे असोनागुम् रूपमन्नस्य मयि श्रेश्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियम् भासय मे कुले मातरम् पद्ममालिनीम् आपस्रजन्तु स्निग्धानि जिक्लेतमस मे गृहे निजदेवीम् मातरम् त्रियम् वासय मे कुले आर्द्राम् व्यक्करिणीम् विष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गळाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनुपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्वान् विन्देयम् पुरुषानहम् यस्वज प्रयतो भूत्वा दुहितायाज्यमन्वहम् श्रियः पञ्चदशश्च श्रीकामसततम् जपेत् आनन्दः कर्दमश्चैव चिक्लेत इति विस्तृताः अशयश्चैत्रयः पुत्रा स्वयम् श्रीरेव देवता पद्मानने पद्मभूरो पद्माक्षे पद्मसम्भवे त्वम् माम् भजस्व पद्माक्षीम् येन सौख्यम् लभाम्यहम् अश्वदायी च गोदायी धनदायी महाधने धनम् मे जुषदाम् देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनम् धान्यम् अस्त्यस्याजा विगोरदम् प्रजानाम् भवसि माता आयुष्मन्तम् करोतु माम् चन्द्राभाम् लक्ष्मीमीशानाम् सूर्याभाम् त्र्यमेश्वरीम् चन्द्रसूर्याग्निसर्वाभाम् श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनम् वायुर्धनम् सूर्यो धनम् वसुः धनमिन्द्रो बृहस्पतिर्वर्णम् धनमस्तुते वैनते यसोमम् पिब सोमम् पिबत पुत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिने न क्रोधो न च मात्सर्यम् न लोभो नाशुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् त्रिसोक्तम् जपेत् सदा वर्षन्तु ते विभावर्दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्म द्विषोजिः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत्पाद पद्मं महि सन्निधस्व यासा पद्मासनस्था विपुलकटितरी पद्मपत्रायताक्षी गम्भीरा वर्तनाभिस्तनवर्णमिता शुभ्रवस्त्रोत्तरीय लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम् दासे भूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्थकटाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधराम्। त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम्। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदाम्। वराङ्कुशोपासनभीतिमुद्राम् करैर्वहन्तीम् कमलासनस्ताम् आलार्ककोटिप्रतिमान् द्विनेत्राम् भजेऽहमम्बाम् जगदीश्वरीम् ताम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। हिरण्यवर्णाम् हरिणीम् सुवर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम्। यस्याम् हिरण्यम् विन्देयम् कामस्वम् पुरुषानहम् अश्वपूर्वाम् रथमज्जाम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमपह्वये श्रीर्मा देवे जुषदाम्। कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिहोपह्वये श्रियम्। चन्द्राम् प्रभासाम् विशसा ज्वलन्तीम् त्रयम् लोके देवजुष्टामुदाराम् ताम् पद्मदेवीम् शरणमहम् प्रपद्ये लक्ष्मीर्मे नश्यताम् त्वाम् वृणे। आदित्यवर्णे तमसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्तिम् ददातु मे। क्षुत्पिपासामलाम् ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्द्यम् च सर्वानिर्नुद मे गृहात्। गन्धद्वारान्तुराधर्षाम् नित्यपुष्टाम् करेषिणीम् ईश्वरेगम् सर्वभूतानाम् तामिहोपह्वये श्रियम्। श्रेर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकोतिम् वाचः सत्यमसेमहे। असोनागुम् रूपमन्नस्य मयि श्रीश्रयताम् विशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियम् वासय मे कुले मातरम् पद्ममालिनीम् आपस्रजन्तु स्निग्धानि जिक्लेतवस मे गृहे। निजदेवीम् मातरम् त्रियम् वासय मे कुले आर्द्राम् व्यक्करिणीम् विष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेद ममावह आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गळाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेद ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम्। यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽस्वान् विन्देयम् पुरुषानहम् यस्वजः प्रयतो भूत्वा दुहितायाज्यमन्वहम् श्रियः पञ्चदशश्च श्रीकामसततम् जपेत्। आनन्दः कर्दमश्चैव चिक्लेत इति विस्तृताः अशयस्ते त्रयः पुत्रा स्वयं श्रीरेव देवता। पद्मानने पद्मभूरो पद्माक्षे पद्मसम्भवे त्वम् माम् भजस्व पद्माक्षीम् येन सौख्यम् लभाम्यहम्। अश्वदायी च गोदायी धनदायी महाधने धनम् मे जुषदाम् देवी सर्वकामार्थसिद्धये। पुत्रपौत्रधनम् धान्यम् मत्स्यस्याजा विगोरदम् प्रजानाम् भवसि माता आयुष्मन्तम् करोतु माम्। चन्द्राभाम् लक्ष्मीमीशानाम् सूर्याभाम् त्रियमेश्वरीम् चन्द्रसूर्याग्निसर्वाभाम् श्रीमहालक्ष्मीमुपास्महे। धनमग्निर्धनम् वायुर्धनम् सूर्यो धनम् वसुः धनमिन्द्रो बृहस्पतिर्वर्णम् धनमस्तु ते। वैनते यसोमम् पिब सोमम् पिबत पुत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिने। न क्रोधो न च मात्सर्यम् न लोभो नाशुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् त्रिसोक्तम् जपेत् सदा। वर्षन्तु ते विभावरदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्म द्विषोजिः। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे। विश्वप्रिये विष्णुमनोऽनुकूले त्वत्पादपद्मम् महि सन्निधस्व। या सा पद्मासनस्था विपुलकटितटी पद्मपत्रा यताक्षी गम्भीरा वर्तनाभिस्तनवर्णमिता शुभ्रवस्त्रोत्तरीय लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यम् सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूत समस्तदेववनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्थकटाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम्। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। पराङ्कुशोपासनभीतिमुद्राम् करे वहन्तीम् कमलासनस्ताम् आलार्ककोटिप्रतिमान् द्विनेत्राम् भजेऽहमम्बाम् जगदीश्वरीम् ताम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्।